पितृ नमः स्वाहा। ओम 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 पितृदेवाय स्वाहा। ओम पितृदेवाय स्वाहा। ओम पितृदेवाय स्वाहा। ओम पितृसुराय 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 स्वाहा। ओम नमो भगवते वासुदेवाय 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 स्वाहा। श्री कृष्णाय वयम नमः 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 स्वाहा। ओम नमो भगवते वासुदेवाय स्वाहा। ओम नमो भगवते नारायणाय स्वाहा। ओम नमो भगवते लक्ष्मी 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 नारायणाय स्वाहा। ओम महालक्ष्मी नमः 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 स्वाहा। श्री राधा कृष्णाभ्याम शरणं मम स्वाहा। श्री राधा कृष्णाभ्याम शरणं मम स्वाहा। श्री राधा कृष्णाभ्याम शरणं मम स्वाहा। इस।